श्रीविष्णुकृतं पृथिवी स्तोत्रम्। विष्णुरुवाच यज्ञसूकरजाया त्वं जयं देहि जयावहे। जय जय जयाधारे जयशीले जयप्रदे। सर्वाधारे सर्वबीजे सर्वशक्ति समन्विते। सर्वकामप्रदे देवी सर्वेष्टं देहि मे भवे। सर्वसस्यालये सर्वसस्याढ्ये सर्वसस्यदे। सर्वसस्यहरे काले सर्वसस्यात्मिके भवे। मङ्गले मङ्गलाधारे मङ्गले मङ्गलप्रदे। मङ्गलार्थे मङ्गलेशे मङ्गलं देहि मे भवे। भूमे भूमिपसर्वस्वे भूमिपालपरायणे। भूमिपाहङ्काररूपे भूमिं देहि च भूमिदे। इदं स्तोत्रं महापुण्यं तां सम्पूज्य च यः पठेत्। कोटि जन्म जन्म स भवेत् भूमिपेश्वरः। भूमिदान कृतं पुण्यं लभते पठनाञ्जनः। भूमिदान हरात् पापान् मुच्यते नात्र संशयः। भूमो वीर्यत्यागपापात् भूमो दीपादिस्थापनात्। पापेन्मुच्यते प्राज्ञः स्तोत्रस्य पठनान्मुने। अश्वमेध शतं पुण्यं लभते नात्र संशयः। यज्ञसूकरजाया त्वं जयं देहि जयावहे। जय जय जयाधारे जयशीले जयप्रदे। सर्वाधारे सर्वबीजे सर्वशक्ति समन्विते। सर्वकामप्रदे देवी सर्वेष्टं देहि मे भवे। सर्वसस्यालये सर्वसस्याढ्ये सर्वसस्यदे। सर्वसस्यहरे काले सर्वसस्यात्मिके भवे। मङ्गले मङ्गलाधारे मङ्गले मङ्गलप्रदे। मङ्गलार्थे मङ्गलेशे मङ्गलं देहि मे भवे। भूमे भूमिपसर्वस्वे भूमिपालपरायणे। भूमिपाहङ्काररूपे भूमिं देहि च भूमिदे। इदं स्तोत्रं महापुण्यं तां सम्पूज्य च यः पठेत्। कोटि जन्म जन्म स भवेत् भूमिपेश्वरः। भूमिदान कृतं पुण्यं लभते पठनाञ्जनः। भूमिदान हरात् पापान् मुच्यते नात्र संशयः। भूमो वीर्यत्यागपापात् भूमो दीपादिस्थापनात्। पापेन्मुच्यते प्राज्ञः स्तोत्रस्य पठनान्मुने। अश्वमेध शतं पुण्यं लभते नात्र संशयः। यज्ञसूकरजाया त्वं जयं देहि जयावहे। जय जय जयाधारे जयशीले जयप्रदे। सर्वाधारे सर्वबीजे सर्वशक्ति समन्विते। सर्वकामप्रदे देवी सर्वेष्टं देहि मे भवे। सर्वसस्यालये सर्वसस्याढ्ये सर्वसस्यदे। सर्वसस्यहरे काले सर्वसस्यात्मिके भवे। मङ्गले मङ्गलाधारे मङ्गले मङ्गलप्रदे। मङ्गलार्थे मङ्गलेशे मङ्गलं देहि मे भवे। भूमे भूमिपसर्वस्वे भूमिपालपरायणे। भूमिपाहङ्काररूपे भूमिं देहि च भूमिदे। इदं स्तोत्रं महापुण्यं तां सम्पूज्य च यः पठेत्। कोटि जन्म जन्म स भवेत् भूमिपेश्वरः। भूमिदान कृतं पुण्यं लभते पठनाञ्जनः। भूमिदान हरात् पापान् मुच्यते नात्र संशयः।
भूमो वीर्यत्यागपापात् भूमो दीपादिस्थापनात् पापेन्मुच्यते प्राज्ञः स्तोत्रस्य पठनान्मुने अश्वमेध शतं पुण्यं लभते नात्र संशयः यज्ञसूकरजाया त्वं जयं देहि जयावहे जय जय जयाधारे जयशीले जयप्रदे सर्वाधारे सर्वबीजे सर्वशक्ति समन्विते सर्वकामप्रदे देवी सर्वेष्टं देहि मे भवे सर्वसस्यालये सर्वसस्याढ्ये सर्वसस्यदे सर्वसस्यहरे काले सर्वसस्यात्मिके भवे मंगले मंगलाधारे मंगले मंगलप्रदे मंगलार्थे मंगलेशे मंगलं देहि मे भवे भूमे भूमिपसर्वस्वे भूमिपालपरायणे भूमिपाहंकाररूपे भूमिं देहि च भूमिदे इदं स्तोत्रं महापुण्यं तां सम्पूज्य च यः पठेत् कोटि जन्म जन्म स भवेत् भूमिपेश्वरः भूमिदान कृतं पुण्यं लभते पठनाञ्जनः भूमिदान हरात् पापान् मुच्यते नात्र संशयः भूमो वीर्यत्यागपापात् भूमो दीपादिस्थापनात् पापेन्मुच्यते प्राज्ञः स्तोत्रस्य पठनान्मुने अश्वमेध शतं पुण्यं लभते नात्र संशयः यज्ञसूकरजाया त्वं जयं देहि जयावहे जय जय जयाधारे जयशीले जयप्रदे सर्वाधारे सर्वबीजे सर्वशक्ति समन्विते सर्वकामप्रदे देवी सर्वेष्टं देहि मे भवे सर्वसस्यालये सर्वसस्याढ्ये सर्वसस्यदे सर्वसस्यहरे काले सर्वसस्यात्मिके भवे मंगले मंगलाधारे मंगले मंगलप्रदे मंगलार्थे मंगलेशे मंगलं देहि मे भवे भूमे भूमिपसर्वस्वे भूमिपालपरायणे भूमिपाहंकाररूपे भूमिं देहि च भूमिदे इदं स्तोत्रं महापुण्यं तां सम्पूज्य च यः पठेत् कोटि जन्म जन्म स भवेत् भूमिपेश्वरः भूमिदान कृतं पुण्यं लभते पठनाञ्जनः भूमिदान हरात् पापान् मुच्यते नात्र संशयः भूमो वीर्यत्यागपापात् भूमो दीपादिस्थापनात् पापेन्मुच्यते प्राज्ञः स्तोत्रस्य पठनान्मुने अश्वमेध शतं पुण्यं लभते नात्र संशयः यज्ञसूकरजाया त्वं जयं देहि जयावहे जय जय जयाधारे जयशीले जयप्रदे सर्वाधारे सर्वबीजे सर्वशक्ति समन्विते सर्वकामप्रदे देवी सर्वेष्टं देहि मे भवे सर्वसस्यालये सर्वसस्याढ्ये सर्वसस्यदे सर्वसस्यहरे काले सर्वसस्यात्मिके भवे मंगले मंगलाधारे मंगले मंगलप्रदे मंगलार्थे मंगलेशे मंगलं देहि मे भवे भूमे भूमिपसर्वस्वे भूमिपालपरायणे भूमिपाहंकाररूपे भूमिं देहि च भूमिदे इदं स्तोत्रं महापुण्यं तां सम्पूज्य च यः पठेत् कोटि जन्म जन्म स भवेत् भूमिपेश्वरः
भूमिदान कृतं पुण्यं लभते पठनाञ्जनः भूमिदान हरात् पापान् मुच्यते नात्र संशयः भूमो वीर्यत्यागपापात् भूमो दीपादिस्थापनात् पापेन्मुच्यते प्राज्ञः स्तोत्रस्य पठनान्मुने अश्वमेध शतं पुण्यं लभते नात्र संशयः यज्ञसूकरजाया त्वं जयं देहि जयावहे जय जय जयाधारे जयशीले जयप्रदे सर्वाधारे सर्वबीजे सर्वशक्ति समन्विते सर्वकामप्रदे देवी सर्वेष्टं देहि मे भवे सर्वसस्यालये सर्वसस्याढ्ये सर्वसस्यदे सर्वसस्यहरे काले सर्वसस्यात्मिके भवे मंगले मंगलाधारे मंगले मंगलप्रदे मंगलार्थे मंगलेशे मंगलं देहि मे भवे भूमे भूमिपसर्वस्वे भूमिपालपरायणे भूमिपाहंकाररूपे भूमिं देहि च भूमिदे इदं स्तोत्रं महापुण्यं तां सम्पूज्य च यः पठेत् कोटि जन्म जन्म स भवेत् भूमिपेश्वरः भूमिदान कृतं पुण्यं लभते पठनाञ्जनः भूमिदान हरात् पापान् मुच्यते नात्र संशयः भूमो वीर्यत्यागपापात् भूमो दीपादिस्थापनात् पापेन्मुच्यते प्राज्ञः स्तोत्रस्य पठनान्मुने अश्वमेध शतं पुण्यं लभते नात्र संशयः यज्ञसूकरजाया त्वं जयं देहि जयावहे जय जय जयाधारे जयशीले जयप्रदे सर्वाधारे सर्वबीजे सर्वशक्ति समन्विते सर्वकामप्रदे देवी सर्वेष्टं देहि मे भवे सर्वसस्यालये सर्वसस्याढ्ये सर्वसस्यदे सर्वसस्यहरे काले सर्वसस्यात्मिके भवे मंगले मंगलाधारे मंगले मंगलप्रदे मंगलार्थे मंगलेशे मंगलं देहि मे भवे भूमे भूमिपसर्वस्वे भूमिपालपरायणे भूमिपाहंकाररूपे भूमिं देहि च भूमिदे इदं स्तोत्रं महापुण्यं तां सम्पूज्य च यः पठेत् कोटि जन्म जन्म स भवेत् भूमिपेश्वरः भूमिदान कृतं पुण्यं लभते पठनाञ्जनः भूमिदान हरात् पापान् मुच्यते नात्र संशयः भूमो वीर्यत्यागपापात् भूमो दीपादिस्थापनात् पापेन्मुच्यते प्राज्ञः स्तोत्रस्य पठनान्मुने अश्वमेध शतं पुण्यं लभते नात्र संशयः यज्ञसूकरजाया त्वं जयं देहि जयावहे जय जय जयाधारे जयशीले जयप्रदे सर्वाधारे सर्वबीजे सर्वशक्ति समन्विते सर्वकामप्रदे देवी सर्वेष्टं देहि मे भवे सर्वसस्यालये सर्वसस्याढ्ये सर्वसस्यदे सर्वसस्यहरे काले सर्वसस्यात्मिके भवे मंगले मंगलाधारे मंगले मंगलप्रदे मंगलार्थे मंगलेशे मंगलं देहि मे भवे भूमे भूमिपसर्वस्वे भूमिपालपरायणे भूमिपाहंकाररूपे भूमिं देहि च भूमिदे
इदं स्तोत्रं महापुण्यं तां सम्पूज्य च यः पठेत् कोटि जन्म जन्म स भवेत् भूमिपेश्वरः। भूमिदान कृतं पुण्यं लभते पठनाञ्जनः। भूमिदान हरात् पापान् मुच्यते नात्र संशयः। भूमो वीर्यत्यागपापात् भूमो दीपादिस्थापनात् पापेन्मुच्यते प्राज्ञः स्तोत्रस्य पठनान्मुने। अश्वमेध शतं पुण्यं लभते नात्र संशयः। यज्ञसूकरजाया त्वं जयं देहि जयावहे। जय जय जयाधारे जयशीले जयप्रदे। सर्वाधारे सर्वबीजे सर्वशक्ति समन्विते। सर्वकामप्रदे देवी सर्वेष्टं देहि मे भवे। सर्वसस्यालये सर्वसस्याढ्ये सर्वसस्यदे। सर्वसस्यहरे काले सर्वसस्यात्मिके भवे। मङ्गले मङ्गलाधारे मङ्गले मङ्गलप्रदे। मङ्गलार्थे मङ्गलेशे मङ्गलं देहि मे भवे। भूमे भूमिपसर्वस्वे भूमिपालपरायणे। भूमिपाहङ्काररूपे भूमिं देहि च भूमिदे। इदं स्तोत्रं महापुण्यं तां सम्पूज्य च यः पठेत् कोटि जन्म जन्म स भवेत् भूमिपेश्वरः। भूमिदान कृतं पुण्यं लभते पठनाञ्जनः। भूमिदान हरात् पापान् मुच्यते नात्र संशयः। भूमो वीर्यत्यागपापात् भूमो दीपादिस्थापनात् पापेन्मुच्यते प्राज्ञः स्तोत्रस्य पठनान्मुने। अश्वमेध शतं पुण्यं लभते नात्र संशयः। यज्ञसूकरजाया त्वं जयं देहि जयावहे। जय जय जयाधारे जयशीले जयप्रदे। सर्वाधारे सर्वबीजे सर्वशक्ति समन्विते। सर्वकामप्रदे देवी सर्वेष्टं देहि मे भवे। सर्वसस्यालये सर्वसस्याढ्ये सर्वसस्यदे। सर्वसस्यहरे काले सर्वसस्यात्मिके भवे। मङ्गले मङ्गलाधारे मङ्गले मङ्गलप्रदे। मङ्गलार्थे मङ्गलेशे मङ्गलं देहि मे भवे। भूमे भूमिपसर्वस्वे भूमिपालपरायणे। भूमिपाहङ्काररूपे भूमिं देहि च भूमिदे। इदं स्तोत्रं महापुण्यं तां सम्पूज्य च यः पठेत् कोटि जन्म जन्म स भवेत् भूमिपेश्वरः। भूमिदान कृतं पुण्यं लभते पठनाञ्जनः। भूमिदान हरात् पापान् मुच्यते नात्र संशयः। भूमो वीर्यत्यागपापात् भूमो दीपादिस्थापनात् पापेन्मुच्यते प्राज्ञः स्तोत्रस्य पठनान्मुने। अश्वमेध शतं पुण्यं लभते नात्र संशयः। यज्ञसूकरजाया त्वं जयं देहि जयावहे। जय जय जयाधारे जयशीले जयप्रदे। सर्वाधारे सर्वबीजे सर्वशक्ति समन्विते। सर्वकामप्रदे देवी सर्वेष्टं देहि मे भवे। सर्वसस्यालये सर्वसस्याढ्ये सर्वसस्यदे। सर्वसस्यहरे काले सर्वसस्यात्मिके भवे। मङ्गले मङ्गलाधारे मङ्गले मङ्गलप्रदे। मङ्गलार्थे मङ्गलेशे मङ्गलं देहि मे भवे।
भूमे भूमिपसर्वस्वे भूमिपालपरायणे भूमिपाहङ्काररूपे भूमिं देहि च भूमिदे। इदं स्तोत्रं महापुण्यं तां सम्पूज्य च यः पठेत् कोटि जन्म जन्म स भवेत् भूमिपेश्वरः। भूमिदान कृतं पुण्यं लभते पठनाञ्जनः भूमिदान हरात् पापान् मुच्यते नात्र संशयः। भूमो वीर्यत्यागपापात् भूमो दीपादिस्थापनात् पापेन्मुच्यते प्राज्ञः स्तोत्रस्य पठनान्मुने। अश्वमेध शतं पुण्यं लभते नात्र संशयः। यज्ञसूकरजाया त्वं जयं देहि जयावहे। जय जय जयाधारे जयशीले जयप्रदे। सर्वाधारे सर्वबीजे सर्वशक्ति समन्विते। सर्वकामप्रदे देवी सर्वेष्टं देहि मे भवे। सर्वसस्यालये सर्वसस्याढ्ये सर्वसस्यदे। सर्वसस्यहरे काले सर्वसस्यात्मिके भवे। मङ्गले मङ्गलाधारे मङ्गले मङ्गलप्रदे। मङ्गलार्थे मङ्गलेशे मङ्गलं देहि मे भवे। भूमे भूमिपसर्वस्वे भूमिपालपरायणे भूमिपाहङ्काररूपे भूमिं देहि च भूमिदे। इदं स्तोत्रं महापुण्यं तां सम्पूज्य च यः पठेत् कोटि जन्म जन्म स भवेत् भूमिपेश्वरः। भूमिदान कृतं पुण्यं लभते पठनाञ्जनः भूमिदान हरात् पापान् मुच्यते नात्र संशयः। भूमो वीर्यत्यागपापात् भूमो दीपादिस्थापनात् पापेन्मुच्यते प्राज्ञः स्तोत्रस्य पठनान्मुने। अश्वमेध शतं पुण्यं लभते नात्र संशयः। यज्ञसूकरजाया त्वं जयं देहि जयावहे। जय जय जयाधारे जयशीले जयप्रदे। सर्वाधारे सर्वबीजे सर्वशक्ति समन्विते। सर्वकामप्रदे देवी सर्वेष्टं देहि मे भवे। सर्वसस्यालये सर्वसस्याढ्ये सर्वसस्यदे। सर्वसस्यहरे काले सर्वसस्यात्मिके भवे। मङ्गले मङ्गलाधारे मङ्गले मङ्गलप्रदे। मङ्गलार्थे मङ्गलेशे मङ्गलं देहि मे भवे। भूमे भूमिपसर्वस्वे भूमिपालपरायणे भूमिपाहङ्काररूपे भूमिं देहि च भूमिदे। इदं स्तोत्रं महापुण्यं तां सम्पूज्य च यः पठेत् कोटि जन्म जन्म स भवेत् भूमिपेश्वरः। भूमिदान कृतं पुण्यं लभते पठनाञ्जनः भूमिदान हरात् पापान् मुच्यते नात्र संशयः। भूमो वीर्यत्यागपापात् भूमो दीपादिस्थापनात् पापेन्मुच्यते प्राज्ञः स्तोत्रस्य पठनान्मुने। अश्वमेध शतं पुण्यं लभते नात्र संशयः। यज्ञसूकरजाया त्वं जयं देहि जयावहे। जय जय जयाधारे जयशीले जयप्रदे। सर्वाधारे सर्वबीजे सर्वशक्ति समन्विते। सर्वकामप्रदे देवी सर्वेष्टं देहि मे भवे। सर्वसस्यालये सर्वसस्याढ्ये सर्वसस्यदे। सर्वसस्यहरे काले सर्वसस्यात्मिके भवे।
मङ्गले मङ्गलाधारे मङ्गले मङ्गलप्रदे मङ्गलार्थे मङ्गलेशे मङ्गलं देहि मे भवे। भूमे भूमिपसर्वस्वे भूमिपालपरायणे भूमिपाहङ्काररूपे भूमिं देहि च भूमिदे। इदं स्तोत्रं महापुण्यं तां सम्पूज्य च यः पठेत् कोटि जन्म जन्म स भवेत् भूमिपेश्वरः। भूमिदान कृतं पुण्यं लभते पठनाञ्जनः। भूमिदान हरात् पापान् मुच्यते नात्र संशयः। भूमो वीर्यत्यागपापात् भूमो दीपादिस्थापनात् पापेन्मुच्यते प्राज्ञः स्तोत्रस्य पठनान्मुने। अश्वमेध शतं पुण्यं लभते नात्र संशयः। यज्ञसूकरजाया त्वं जयं देहि जयावहे। जय जय जयाधारे जयशीले जयप्रदे सर्वाधारे सर्वबीजे सर्वशक्ति समन्विते सर्वकामप्रदे देवी सर्वेष्टं देहि मे भवे। सर्वसस्यालये सर्वसस्याढ्ये सर्वसस्यदे सर्वसस्यहरे काले सर्वसस्यात्मिके भवे। मङ्गले मङ्गलाधारे मङ्गले मङ्गलप्रदे मङ्गलार्थे मङ्गलेशे मङ्गलं देहि मे भवे। भूमे भूमिपसर्वस्वे भूमिपालपरायणे भूमिपाहङ्काररूपे भूमिं देहि च भूमिदे। इदं स्तोत्रं महापुण्यं तां सम्पूज्य च यः पठेत् कोटि जन्म जन्म स भवेत् भूमिपेश्वरः। भूमिदान कृतं पुण्यं लभते पठनाञ्जनः। भूमिदान हरात् पापान् मुच्यते नात्र संशयः। भूमो वीर्यत्यागपापात् भूमो दीपादिस्थापनात् पापेन्मुच्यते प्राज्ञः स्तोत्रस्य पठनान्मुने। अश्वमेध शतं पुण्यं लभते नात्र संशयः। यज्ञसूकरजाया त्वं जयं देहि जयावहे। जय जय जयाधारे जयशीले जयप्रदे सर्वाधारे सर्वबीजे सर्वशक्ति समन्विते सर्वकामप्रदे देवी सर्वेष्टं देहि मे भवे। सर्वसस्यालये सर्वसस्याढ्ये सर्वसस्यदे सर्वसस्यहरे काले सर्वसस्यात्मिके भवे। मङ्गले मङ्गलाधारे मङ्गले मङ्गलप्रदे मङ्गलार्थे मङ्गलेशे मङ्गलं देहि मे भवे। भूमे भूमिपसर्वस्वे भूमिपालपरायणे भूमिपाहङ्काररूपे भूमिं देहि च भूमिदे। इदं स्तोत्रं महापुण्यं तां सम्पूज्य च यः पठेत् कोटि जन्म जन्म स भवेत् भूमिपेश्वरः। भूमिदान कृतं पुण्यं लभते पठनाञ्जनः। भूमिदान हरात् पापान् मुच्यते नात्र संशयः। भूमो वीर्यत्यागपापात् भूमो दीपादिस्थापनात् पापेन्मुच्यते प्राज्ञः स्तोत्रस्य पठनान्मुने। अश्वमेध शतं पुण्यं लभते नात्र संशयः। यज्ञसूकरजाया त्वं जयं देहि जयावहे। जय जय जयाधारे जयशीले जयप्रदे सर्वाधारे सर्वबीजे सर्वशक्ति समन्विते सर्वकामप्रदे देवी सर्वेष्टं देहि मे भवे।
सर्वसस्यालये सर्वसस्याढ्ये सर्वसस्यदे सर्वसस्यहरे काले सर्वसस्यात्मिके भवे। मंगले मंगलाधारे मंगले मंगलप्रदे मंगलार्थे मंगले से मंगलम देहि मे भवे। भूमे भूमिपसर्वस्वे भूमिपालपरायणे भूमिपाहंकाररूपे भूमिं देहि च भूमिदे। इदं स्तोत्रं महापुण्यं तां सम्पूज्य च यः पठेत् कोटि कोटि जन्म जन्म स भवेत् भूमिपेश्वरः। भूमिदान कृतं पुण्यं लभते पठनाञ्जनः। भूमिदान हरात् पापान् मुच्यते नात्र संशयः। भूमो वीर्यत्यागपापात् भूमो दीपादिस्थापनात् पापेन्मुच्यते प्राज्ञः स्तोत्रस्य पठनान्मुने। अश्वमेध शतं पुण्यं लभते नात्र संशयः। श्री ब्रह्मवैवर्त महापुराणे प्रकृतिखण्डे विष्णुकृतं पृथ्वी स्तोत्रम् श्री पृथिव्यार्पणमस्तु। ओम श्री भूम्यै नमः।